सकुटुम्ब ताळ्ळूरु गोत्रस्य जयराम प्रसाद नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्ब सपरिवार समेतस्य पैडिपाळ गोत्रस्य सत्यनारायण नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्ब सपरिवार समेतस्य पैडिपाळ गोत्रस्य वीरवेंकट राजेंद्र नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्ब सपरिवार समेतस्य पंचल गोत्रस्य श्रीनिवास नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्ब सपरिवार समेतस्य वसिष्ठ गोत्रस्य सत्यनारायण नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्ब सपरिवार समेतस्य वसिष्ठ गोत्रस्य वेंकट सुब्बराव नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्ब सपरिवार समेतस्य पैडिपाळ गोत्रस्य राधाकृष्ण प्रसाद नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्ब सपरिवार समेतस्य पैडिपाळ गोत्रस्य मुरली प्रसाद नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्ब सपरिवार समेतस्य मरट्ल गोत्रस्य नारायणराव नामधेयस्य धर्मपत्नी समेतस्य सकुटुम्ब सपरिवार समेतस्य श्रीलकुलगोत्रवत्याः दमयन्ति नामधेयवत्याः सपरिवार समेताय पैडिपाळ गोत्रवत्याः ललितकुमारी नामधेयवत्याः सपरिवार समेताय गोगुनोळगोत्रस्य सीताराम नागमल्लेश्वरराव नामधेयस्य।